अथ यजुर्वेद संहितायाम् एकविंशतितमः अध्यायः। ॐ इमं मे वरुणश्रुधी हवमद्या च मृडय त्वामवस्युराचके तत्त्वायामि ब्रह्मणा वन्दमानस्तदा शास्त्रे यजमानो हविर्भिः अहेडमानो वरुणेः बोध्युरुशंसमान आयुः प्रमोषीः। त्वं नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वयासि सिष्ठाः यजिष्ठो वह्नितमाशो शुचाणो विश्वा द्वेषांसि प्रमुमुग्ध्यस्म स त्वं नो अग्ने अवमो भवोति नेदिष्ठो अस्या उषसो विष्टौ अवयक्ष्वनो वरुणं रराणो वीहि मृडीकं सुहवो न एधिः महीमूषु मातरं सुव्रतानामृतस्य पत्नीमवसेहुवेम तुविक्षत्रमजरन्ति मुरीचिं सुशर्माणम् अदितिं सुप्रणीतिम् सुत्रामाणं पृथिवीं द्यामनेहसं सुशर्माणमदितिं सुप्रणीतिम् दैवीं नावं स्वरित्रामनागसंस्रवन्तीमारुहेमा स्वस्तये सुनावमारुह्येयम् अस्रवन्तीमनागसं शतारित्रां स्वस्तये आनो मित्रावरुणा घृतैर्गव्यूतिमुक्षतं मध्वा रजांसि सुक्रतु प्रवाहवासिश्रितं जीवसेन आनो गव्यूतिमुक्षतं घृतेन आमाजने श्रवयतं युवाना श्रुतं मे मित्रावरुणा हुवेमाम् शन्नो भवन्तु वाजिनो हवेषु देवतामितद्रवः स्वर्गाः जम्भयन्तो हिम्ब्रिकं रक्षांसि सनेमि अस्मद्युवन्नमैवाहम् वाजे वाजेवत वाजिनो नो धनेषु विप्रा अमृतारितज्ञाः अस्य मध्वा पिबत मादयध्वं तृप्ता यात पथिभिर्देवयानैः समिद्धो अग्निः समिधा सुसमिद्धो वरेण्यः गायत्री छन्द इन्द्रियं त्र्यभिर्गौर्वयो दधुः तनून् पात् शुचिव्रतस्तनून् पात् सरस्वती उष्णिहा छन्द इन्द्रियं दित्यवाड्गौर्वयो दधुः इडाभिरग्निरीड्यः सोमो देवो अमर्त्यः अनुष्टुप् छन्द इन्द्रियं पञ्चाभिर्गौर्वयो दधुः सुबर्हिरग्निपूषण्वान् तीर्णबर्हिरमर्त्यः बृहति छन्द इन्द्रियं त्रिवत्सो गौर्वयो दधुः दूरो देवी दिशो मही ब्रह्मा देवो बृहस्पतिः पङ्क्तिश्छन्द इहेन्द्रियं तुर्यवाट् गौर्वयो दधुः उषेयव्भिः सुपेशसा विश्वे देवा अमर्त्याः त्रिष्टुप् छन्द इहेन्द्रियं षष्ठवाट् गौर्वयो दधुः दैव्या होतारा वृषज इन्द्रेण सयुजायुजां जगति छन्द इन्द्रियं मनड्वान् गौर्वयो दधुः तिस्र इडा सरस्वती भारती मरुतो विषहम् विराट् छन्द इहेन्द्रियं धेनुर्गौर्नवयो दधुः त्वष्टा तुरीपो अद्भुत इन्द्राग्नि पुष्टिन्वर्धनम् द्विपदा छन्द इन्द्रियं मुक्षा गौर्नवयो दधुः शमितानो वनस्पतिः श्रविता प्रसुवन्भगम् ककुप्छन्द इहेन्द्रियं वशावे हद्वयो दधुः स्वाहा यज्ञं वरुणा सुक्षत्रो भेषजं कर अतिच्छन्दा इन्द्रियं बृहद्ऋषभो गौर्वयो दधुः वसन्तेन ऋतुना देवा वसवत्रिवृतास्तुताः रथन्तरेण तेजसा हविरिन्द्रे वयो दधुः ग्रीष्मेण ऋतुना देवा रुद्रा पञ्चदशे स्तुताः बृहता यशसा बलं हविरिन्द्रे वयो दधुः
वर्षाभिऋतुनादित्यास्तो मे सप्तदशे स्तुताम् वैरूपेण विशौजषाः वीरेन्द्रे वयो दधूम् शारदेन ऋतुना देवा एकविंशतिर्षविर्वस्तुताम् वैराजेन श्रिया श्रियं हविरिन्द्रे वयो दधूम् हेमन्तेन ऋतुना देवास्त्रिनवे मरुतस्तुताम् बलेन शक्वरी सहो हविरिन्द्रे वयो दधूम् शैशिरेण ऋतुना देवास्त्रयस्त्रिंशेऽमृतास्तुताम् सत्येन रेवती क्षत्रं हविरिन्द्रे वयो दधूम् होतायक्षत्समिधाग्निं बृहस्पते अश्विनेन्द्रं सरस्वतीमजो धूम्रो नगो धूमै कुवलैर्वैशजं मधुषष्पैर्न तेज इन्द्रियं पयः सोमः परिश्रुता घृतं मधुभिन्त्वाज्यस्य होतर्यजम् होतायक्षत्तनूनपा सरस्वतीमभिर्मेषो न भेषजं पथां मधुमताभरन्नश्विन्नेन्द्राय वीर्यं वदरैरुपवाकाभिर्भेषजं तोक्मभिपया सोमः परिश्रुता घृतं मधुव्यन्त्वाज्यस्य होतर्यजम् होतायक्षन्नराशंसं न नग्नहुं पतिं सुरया भेषजं मेष सरस्वती विषग्रथो न चन्द्रे अश्विनोर्वपा इन्द्रस्य वीर्यं वदरैरुपवाकाभिर्भेषजं तोक्मभिपय सोमः परिश्रुता घृतं मधुव्यन्त्वाज्यस्य होतर्यजम् होतायक्षर्जितं आजुह्वान सरस्वतीमिन्द्रं बलेन वर्धयन् ऋषभेण गवेमिन्द्रियवश्विनेन्द्राय भेषजं यवै कर्कन्दुभिर्मधुलायैनमासरं पयः सोमः परिश्रुता घृतं मधुव्यन्त्वाज्यस्य होतर्यजम् होतायक्षद्बर्हिरूर्णं मृदाभिषङ्ना सत्याभिषजाश्विनाश्वाशिशुमती विशग्धेनुः सरस्वती विशग्धुन्द्राय भेषजं पयः सोमः परिश्रुता घृतं मधुव्यन्त्वाज्यस्य होतर्यजम् होतायक्षद्नुरोदिशः कवश्यो न विचस्वती न दुरोदिशः इन्द्रो न रोदसी दुहे दुषे धेनु सरस्वती अश्विनेन्द्राय भेषजं शुक्रं न ज्योतिरिन्द्रियं पयः सोमः परिश्रुता घृतं मधुव्यन्त्वाज्यस्य होतर्यजम् होतायक्षत्सुपेशशोषे नक्तं दिवाश्विना समञ्जाते सरस्वत्या तुषिमिन्द्रं न भेषजं शेनो न रजसा हृदा श्रिया नमासरं पयः सोमः परिश्रुता घृतं मधुव्यन्त्वाज्यस्य होतर्यजम् होतायक्षद्दैव्या होतारा विषजाश्विना इन्द्रं न जागृभि दिवा नक्तं न भेषजै शोषं सरस्वती विषक्सीसेन दुह इन्द्रियं पयः सोमः परिश्रुता घृतं मधुव्यन्त्वाज्यस्य होतर्यजम् होतायक्षत्तिस्रो देवीर्न भेषजं त्रयस्त्रिधा तवोपसो हिरण्यमश्विनेडा न भारती वाचा सरस्वती मह इन्द्राय दुह इन्द्रियं पयः सोमः परिश्रुता घृतं मधुव्यन्त्वाज्यस्य होतर्यजम् होतायक्षत्सुरेतसं वृषभं नर्यापसं त्वष्टारमिन्द्रमश्विना विषजं न सरस्वती मोजो न ज्योतिरिन्द्रियं वृको नरवसो वृषं यशः सुरया भेषजं श्रिया नमासरं पयः सोमः परिश्रुतः घृतं मधुव्यन्त्वाज्यस्य होतर्यजम् होतायक्षद्वनस्पतिं शमितारं शतक्रतुं भीमं न मन्युं राजानं व्याघ्रं नमसाश्विना भामं सरस्वती विषगिन्द्राय दुह इन्द्रियं पयः सोमः परिश्रुता घृतं मधुव्यन्त्वाज्यस्य होतर्यजः